श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ अष्टमोऽध्यायः। நான்காவது ஸ்கந்தம் எட்டாவது அத்தியாயம். துருவன் காட்டிற்கு செல்லுதல். மைத்ரேய உவாச்ச சனகாத்யாநாரதश्च ருபுர்ஹம்சோருணிர்யதிः नैते गृहान् ब्रह्मसुता ह्यावसन्नूध्वरेतसः मृषा धर्मस्य भार्यासीत् दम्भं मायां च शत्रुहन् असूतमिथुनं तत्तु निर्वृतिर्जगृहे प्रजः तयोः समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्तिस्वसा कलिः दुरुक्तौ कलिराधत्त भयं मृत्युं च सत्तम तयोश्च मिथुनं जज्ञे यातनानिरयस्तथा संग्रहेण मयाख्यातः प्रतिसर्गस्तवानग त्रिश्रुत्वैतत्पुमान् पुण्यं विधुनोत्यात्मनो मलम् अथातः कीर्तये वंशं पुण्यकीर्ते कुरुद्वः स्वायम्भुवस्यापि मनोर्हरेरंशास जन्मनः प्रियव्रतोत्तानपादौ शतरूपापते सुतौ वासुदेवस्य कलया रक्षायां जगतस्थितौ जाये उत्तानपादस्य सुनीतिः सुरुचिस्तयोः सुरुचिप्रेयसी पत्युर्नेतरा यत्सुतो ध्रुवः एकदा सुरुचेः पुत्रम् अङ्गमारोप्य लालयन् उत्तमं नारुरुक्षन्तं ध्रुवं राजाप्यनन्दत तथा चिकीर्षमाणं तं सपत्न्यास्तनयं ध्रुवं सुरुचिशृण्वतो राज्ञः शीर्ष्यमाहाति गर्विता न वत्स नृपतेर्धिष्ण्यं भवानारोढुमर्हति न गृहीतो मया यत्त्वं कुक्षावपि नृपात्मजः बालोऽसि बतनात्मानम् अन्यस्त्रीगर्भसंभृतं नूनं वेद भवान् यस्य दुर्लभेत्थे मनोरथः तपसाराध्य पुरुषं तस्यैवानुग्रहेण मे गर्भे त्वं साधयात्मानं यदीच्छसि नृपासनं मैत्रेय उवाच मातुः सपत्न्या स दुरुक्तिविद्धः श्वशन् रुषा दण्डहतो यथा हित्वा मिषन्तं पितरं सन्नवाचं जगाम मातुः प्ररुदन् सकाशं तं निःश्वसन्तं स्फुरितादरोष्ठं सुनीतिरुत्सङ्ग उदुह्य बालं निशम्य तत्पौरमुखान्नितान्तं सा विव्यते यद्गतितं सपत्न्या सोत्सृज्य धैर्यं विललापशोक तावाग्निनादावलतेव बाला वाक्यं सपत्न्या स्मरति सरोजश्रिया दृशा बाष्पकलामुवाह दीर्घं श्वसन्ती वृजिनस्य पारमपश्यति बालकमाह बाला मामङ्गलं तात परेषु मंस्था भुङ्क्ते जनो यद्भरदुःखदस्तत् सत्यं सुरुच्याभिहितं भवान् मे यद्दुर्भगाया उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वा वोढुमिटस्पतिर्मां
आतिष्ठतत्तात विमत्सरस्त्वम् उक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदि च सेध्यासनमुत्तमो यता यस्याङ्घ्रिपद्मं परिचर्य विश्व विभावनायात्तगुणाभिपत्तेः अजोत्यतिष्ठत् खलु पारमेष्ठ्यं पदं जितात्मश्वसनाभिवन्द्यं तथा मनुर्वो भगवान् पितामहो यमेकमत्या पुरुदक्षिणैर्मखैः इष्ट्वाभिभेते दुरवापमन्यतो भौमं सुखं दिव्यमथापवर्ग्यं तमेव वत्साश्रयभृत्य वत्सलं मुमुक्षुभिर्मृग्यपदाब्जपद्धतिम् अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य भजस्व पूरुषं नान्यं ततः पद्मपलाशलोचनात् दुःखच्छिदं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गविमृग्यमानया मैत्रेय उवाच एवं सञ्जल्पितं मातुराकन्यार्थागमं वचः सन्नियम्यात्मनात्मानं निश्चक्राम पितुः पुरात् नारदस्तत् उपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितं स्पृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः अहो तेजक्षत्रियाणां मानभङ्गममृष्यतां बालोऽप्ययं हृदा धत्ते यत्समातुरसद्वचः नारद उवाच नादुनाभ्यवमानं ते सम्मानं वापि पुत्रक लक्षयामः कुमारस्य सक्तस्य क्रीडनादिषु विकल्पे विद्यमानेऽपि न ह्यसन्तोषहेतवः पुंसो मोहमृते भिन्ना यल्लोके निजकर्मभिः परितुष्येत ततस्तात तावन्मात्रेण पूरुषः दैवोपसादितं यावत् वीक्ष्येश्वरगतिं बुधः अथ मात्रोपदिष्टेन योगेनावरुरुत्ससि यत्प्रसादं स वै पुंसां दुराराध्यो मतो मम मुनयः पदवीं यस्य निस्सङ्गेनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अतो निवर्ततामेष निर्बन्धस्तव निष्फलः यतिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्दैव विहितं स तेन सुखदुःखयोः आत्मानं दोषयन् देहि तमसः पारमृच्छति गुणाधिकान्मुदं लिप्सेद् अनुक्रोशं गुणाधमात् मैत्रीं समानादन्विच्छेन्न तापैरभिभूयते ध्रुव उवाच सोऽयं शमो भगवता सुखदुःखहतात्मनां दर्शितः कृपया पुंसां दुर्दर्शोऽस्मद्विदैस्तु यः अथाभिमे विनिस्तस्य क्षात्रं घोरमुपेयुषः सुरुच्याधुर्वचो बाणैर्न भिन्ने श्रयते हृदि पदं त्रिभुवनोत्कृष्टं जिगीषोस्साधु वर्त्म मे ब्रूह्यस्मत्पितृभिर्ब्रह्मन् अन्यैरप्यनधिष्ठितं नूनं भवान् भगवतो योऽङ्गजः परमेष्ठिनः
विदुतन् अटते वीणां हितार्थं जगतोऽर्कवत्। मैत्रेय उवाच इत्युदाहृतमाकर्ण्य भगवान् नारदस्तदा प्रीतः प्रत्याहतं बालं सद्वाक्यमनुकम्पया। नारद उवाच जनन्याभिहितः पन्थाः स वै निःश्रेयसस्य ते। भगवान् वासुदेवस्तं भज तत्प्रवणात्मना धर्मार्थकाममोक्षाख्यं य इच्छेत् श्रेय आत्मनः। एकमेव हरेस्तत्र कारणं पादसेवनं तत्तात गच्छ भद्रं ते यमुनायास्तटं शुचि। पुण्यं मधुवनं यत्र सान्निध्यं नित्यदा हरेः स्नात्वानुसवनं तस्मिन् कालिन्द्या सलिले शिवे कृत्वोचितानि निवसन् आत्मनः कल्पितासनः। प्राणायामेन त्रिवृता प्राणेन्द्रियमनोमलं शनैर्व्युधस्यापि ध्यायेत् मनसा गुरुणा गुरुं। प्रसादाभिमुखं शश्वत्प्रसन्नवदने क्षणं सुनासं सुभ्रुवं चारुकपोलं सुरसुन्दरं तरुणं रमणीयाङ्गम् अरुणोष्ठेक्षणादरं प्रणताश्रयणं रम्णं शरण्यं करुणार्णवं श्रीवत्साङ्गं घनश्यामं पुरुषं वनमालिनं शङ्खचक्रगदापद्मैरभिव्यक्तचतुर्भुजं किरीटिनं कुण्डलिनं केयूरवलयान्वितं कौस्तुभाभरणग्रीवं पीतकौशेयवाससं काञ्चीकलापपर्यस्तं लसत्काञ्चननूपुरं दर्शनीयतमं शान्तं मनोनयनवर्धनं पद्भ्यां नखमणिश्रेण्या विलसद्भ्यां समर्चतां हृत्पद्मकर्णिकाधिष्ण्यम् आक्रम्यात्मन्यवस्थितं स्मयमानमभिध्यायेत् सानुरागावलोकनं नियतेनैकभूतेन मनसा वरदर्शभम्। एवं भगवतो रूपं सुभद्रं ध्यायतो मनः निर्वृत्या परया तूर्णं सम्पन्नं न निवर्तते। जभ्यश्च परमो गुह्यः श्रूयतां मे नृपात्मजः यं सप्तरात्रं प्रपठन् पुमान् पश्यति केचरान्। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मन्त्रेणानेन देवस्य कुर्याद्द्रव्यमयीं बुधः सपर्यां विविधैर्द्रव्यैर्देशकालविभागवित् सलिलैः शुचिभिर्माल्यैर्वन्यैर्मूलफलादिभिः शस्ताङ्गुरांशुकैश्चार्चेत् तुलस्या प्रियया प्रभुं। लब्ध्वा द्रव्यमयीमर्चां क्षित्यम्भ्वादिषु वार्चयेत् आभृतात्मा मुनिः शान्तो यतवाङ्मितवन्यभुक् स्वेच्छावतारचरितैरचिन्त्यनिजमायया करिष्यत्युत्तमश्लोकस्तद्ध्यायेद्धृतयङ्गमम्। परिचर्या भगवतो यावत्यः पूर्वसेविताः तामन्त्रहृदयेनैव प्रयुञ्ज्यान्मन्त्रमूर्तये। एवं कायेन मनसा वचसा च मनोगतं परिचर्यमानो भगवान् भक्तिमत्परिचर्यया पुंसाम् अमायिनां सम्यक् भजतां भाववर्धनः
श्रेयोदिशत्यभिमतं यद्धर्मादिषु देहिनां विरक्तश्चेन्द्रियरतौ भक्तियोगेन भूयसा तं निरन्तरभावेन भजेताद्धाविमुक्तये इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितं तपोवनं गते तस्मिन् प्रविष्टोऽन्तपुरं मुनिः अर्हितार्हनको राज्ञा सुखासीन उवाच तं नारद उवाच राजन् किं ध्यायसे दीर्घं मुखेन परिशुष्यता किं वा नरिष्यते कामो धर्मो वार्थेन संयुतः राजोवाच सुतो मे बालको ब्रह्मन् स्त्रैणेना करुणात्मना निर्वासितः पञ्चवर्षः सह मात्रा महान् कविः अप्यनातं वने ब्रह्मन्मास्मादन्त्र्यबकं वृकाः शान्तं शयानं क्षुदितं परिम्लानमुकाम्बुजम् अहो मे भददौरात्म्यं स्त्रीजितस्योपधारय योऽङ्गं प्रेम्णारुरुक्षन्तं नाभ्यनन्दमसत्तमः नारद उवाच मामाशुचस्वतनयं देवगुप्तं विशाम्पते तत्प्रभावमविज्ञाय प्रावृङ्क्ते यद्यशो जगत् सुदुष्करं कर्म कृत्वा लोकपालैरपि प्रभुः ऐष्यत्यचिरतो राजन् यशो विपुलयंस्तव मैत्रेय उवाच इति देवर्षिणा प्रोक्तं विश्रुत्य जगतीपतिः राजलक्ष्मीमनादृत्य पुत्रमेवान्वचिन्तयत् तत्राभिषिक्तः प्रयतस्तामुपोष्य विभावरीं समाहितः पर्यचरत् ऋष्यादेशेन पूरुषं त्रिरात्रान्ते कपित्तपदराशनः आत्मवृत्त्यनुसारेण मासं निन्येर्चयन् हरिं द्वितीयं च तथा मासं षष्ठेर्भको दिने तृणपर्णादिभिः शीर्णैः कृतान्नोऽभ्यर्चयत् विभुं तृतीयं चानयन्मासं नवमे हनि अभक्ष्य उत्तमश्लोकम् उपादवत्समाधिना चतुर्थम् अपि वै मासं द्वादशे हनि वायुभक्षो जितश्वासो ध्यायन् देवमधारयत् पञ्चमे मास्यनुप्राप्ते जितश्वासो नृपात्मजः ध्यायन् ब्रह्मपदैकेन तस्थौ स्थाणुरिवाचलः सर्वतो मन आकृष्य हृदि भूतेन्द्रियाशयं ध्यायन् भगवतो रूपं नाद्राक्षीत् किञ्चनापरम् आधारं महदाधीनां प्रधानपुरुषेश्वरं ब्रह्मधारयमानस्य त्रयो लोकाश्च कम्पिरे यदैकपादेन स पार्थिवार्भकस्तस्थौ तदङ्गुष्ठनिपीडिता मही न नाम तत्रार्धमिबेन्द्रतिष्ठिता तरीव सव्ये तरतः पदे पदे तस्मिन् अभिध्यायति विश्वमात्मनो द्वारं निरुध्यासुमनन्यया धिया लोकानिरुच्छ्वासनिपीडिता भृशं सलोकपाला शरणं ययुर्हरिं देवा ऊचुः नैवं विधामो भगवन् प्राणरोधं
चराचरस्याखिलसत्त्वधाम्नः विधेहि तन्नो वृजिनात् विमोक्षं प्राप्ता वयं त्वां शरणं शरण्यम्। श्रीभगवानुवाच मा भैष्टबालं तपसो दुरत्ययान् निवर्तयिष्ये प्रतियातस्वधाम यतो हि वः प्राणनिरोध आसीत् औत्तानपादेर्मयि सङ्गतात्मा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवचरित्रं नाम अष्टमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।